षट्पञ्चाशः सर्गः सम्पातिप्रश्नः। उपविष्टास्तु ते सर्वे यस्मिन् प्रायं गिरिस्थले हरयो गृध्रराजश्च तन्देशमुपचक्रमे। सम्पातिर्नाम नाम्ना तु चिरजीवी विहङ्गमः भ्राता जटायुषः श्रीमान् प्रख्याता बलपौरुषः कन्दराधव निष्क्रम्य स विन्ध्यस्य महागिरेः उपविष्टान् हरीन् दृष्ट्वा हृष्टात्मा गिरिमब्रवीत् विधिः किल नरंलोके विधानेनानुवर्तते यथायं हितो भक्ष्यश्चिरान्मह्यमुपागतः परम्पराणां भक्षिष्ये वानराणामृतमृतम् उवाचेदं मचः पक्षी तान् निरीक्ष्य प्लवङ्गमान् तस्य तद्वचनं श्रुत्वा भक्ष्यल्लुब्धस्य पक्षिणः अङ्गदः परमायस्तो हनूमन्तमथाब्रवीत् पश्य सीतापदेशेन साक्षाद्वैवस्वतो यमः इमं देशमनुप्राप्तो वानराणां विपत्तये रामस्य न कृतं कार्यं राज्ञो न च वचः कृताम् हरीणामियमज्ञाता विपत्तिः सहसागता वैदेह्या प्रियकामेन कृतं कर्म जटायुषा गृध्रराजेन यत्तत्र श्रुतं वस्ततशेषतः तथा सर्वाणि भूतानि तिर्यग्यो निगतान्यपि प्रियं कुर्वन्ति रामस्य त्यक्त्वा प्राणान् यथा वयम् अन्योन्यमुपकुर्वन्ति स्नेहकारुण्ययन्त्रिताः तेन तस्योपकारार्थं त्यजतात्मानमात्मना प्रियं कृतं हि रामस्य धर्मज्ञेन जटायुषा राघवार्थे परिश्रान्ता वयं सन्त्यक्तजीविताः कान्तराणि प्रपन्ना स्म न च पश्याम मैथिलीं स सुखी गृध्रराजस्तु रावणेन हतोरणे मुक्तश्च सुग्रीवभयाद्गतश्च परमाङ्गतिं जटायुषो विनाशेन राज्ञो दशरथस्य च हरणेन च वैदेह्याः संशयं हरयो गताः रामलक्ष्मणयोर्वासा अरण्ये सह सीतया राघवस्य च बाणेन वालिनश्च तथा वधः रामकोपादशेषाणां राक्षसानां तथा वधः कैकेय्या वरदानेन इदं हि विकृतं कृतं तदसुखमनुकीर्तितं मचो भुवि पतितांश्च समीक्ष्य वानरान् भृशचलित मातिर्महामतिः कृपणमुदाहृतवान् स गृध्रराट् इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां किष्किन्धाकाण्डे सम्पातिप्रश्नो नाम षट्पञ्चाशः सर्गः। जानकीकान्तस्मरणं जय जय राम राम।